अथ सूर्यस्तुतिः। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं तमो राक्षसहारकम् शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम्। चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहम्। जीवदं श्रीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्याविधभयनाशकम् आरोग्याधिपतिं वन्दे व्याध्याधिकभयनाशकम्। दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करम् तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्तासुरथयानं तं सत्त्वश्चेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिंसंहति विद्रावं गङ्गाप्रभावभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानाच्छविद्युतिं ध्यानप्रशान्तहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्यं मह्यं देहि निरामयं मङ्गलायानभाकोशं मह्यं देहि सुमङ्गलम्। त्यागराजगुरुस्वामी शिष्या पुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं तमो राक्षसहारकम् शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम्। चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहम्। जीवदं श्रीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्याविधभयनाशकम् आरोग्याधिपतिं वन्दे व्याध्याधिकभयनाशकम्। दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करम् तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम्। सप्तासुरथयानं तं सत्त्वश्चेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्। हिंसंहति विद्रावं गङ्गाप्रभावभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम्। उषोगाङ्गेयरागाभं सन्ध्यानानाच्छविद्युतिं ध्यानप्रशान्तहिम्याष्ट्रं भानिधिं प्रणमाम्यहम्। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्यं मह्यं देहि निरामयं मङ्गलायानभाकोशं मह्यं देहि सुमङ्गलम्। त्यागराजगुरुस्वामी शिष्या पुष्पासुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम्। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम्। श्रीरामपूजितं भानुं तमो राक्षसहारकम् शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम्। चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहम्। जीवदं श्रीवसंरक्षं जीवशक्तिप्रदीपकं
जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्याविधभयनाशकम् आरोग्याधिपतिं वन्दे व्याध्याधिकभयनाशकम् दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करम् तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम् सप्तासुरथयानं तं सत्त्वश्चेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम् हिंसंहति विद्रावं गङ्गाप्रभावभासुरम् हिमशेखरसाभासं भानिधिं प्रणमाम्यहम् उषोगाङ्गेयरागाभं सन्ध्यानानाच्छविद्युतिं ध्यानप्रशान्तहिम्याष्ट्रं भानिधिं प्रणमाम्यहम् मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्यं मह्यं देहि निरामयं मङ्गलायान्भाकोशं मह्यं देहि सुमङ्गलं त्यागराजगुरुस्वामी शिष्या पुष्पा सुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम् सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम् श्रीरामपूजितं भानुं तमो राक्षसहारकम् शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहम् जीवदं श्रीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्याविधभयनाशकम् आरोग्याधिपतिं वन्दे व्याध्याधिकभयनाशकम् दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करम् तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहम् सप्तासुरथयानं तं सत्त्वश्चेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम् हिंसंहति विद्रावं गङ्गाप्रभावभासुरम् हिमशेखरसाभासं भानिधिं प्रणमाम्यहम् उषोगाङ्गेयरागाभं सन्ध्यानानाच्छविद्युतिं ध्यानप्रशान्तहिम्याष्ट्रं भानिधिं प्रणमाम्यहम् मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्यं मह्यं देहि निरामयं मङ्गलायान्भाकोशं मह्यं देहि सुमङ्गलं त्यागराजगुरुस्वामी शिष्या पुष्पा सुगीतकं सूर्यनारायणस्तोत्रम् आयुरारोग्यदं शुभम् सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम् श्रीरामपूजितं भानुं तमो राक्षसहारकम् शुद्धसत्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीपप्रकाशं च अन्तश्चक्षुर्विकासकं शिराशिरद्रढीकारं भानिधिं प्रणमाम्यहम् जीवदं श्रीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्याविधभयनाशकम् आरोग्याधिपतिं वन्दे व्याध्याधिकभयनाशकम् दौर्बल्यापोहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करम्
तेजस्करं सुतेजार्कं भानिधिं प्रणमाम्यहं सप्तासुरथयानं तं सत्त्वश्चेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहं हिंसंहति विद्रावं गङ्गाप्रभावभासुरं हिमशेखरसाभासं भानिधिं प्रणमाम्यहम् उषोगाङ्गेयरागाभं सन्ध्यानानाच्छविद्युतिं ध्यानप्रशान्तहिम्याष्ट्रं भानिधिं प्रणमाम्यहं मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्यं मह्यं देहि निरामयं मङ्गलायानभाकोशं मह्यं देहि सुमङ्गलं त्यागराज गुरुस्वामी शिष्या पुष्पा सुगीतकं सूर्यनारायण स्तोत्रम् आयुरारोग्यदं शुभम् इति सूर्यस्तुतिः सम्पूर्णम्।